Chapter 18, Sloka 1. Arjuna Uvacha, Arjuna Uvacha, Arjuna Uvacha, Sannyasasya Mahabaho, Sannyasasya Mahabaho, Sannyasasya Mahabaho, Tattvamichhami Veditum, Tattvamichhami Veditum, Tattvamichhami Veditum. Arjuna उवाच, संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम्। अर्जुन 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 उवाच, संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम्। त्यागस्य च हृषीकेश, त्यागस्य च हृषीकेश, त्यागस्य च हृषीकेश, पृथक्केशिनिषूदन, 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 त्यागस्य च हृषीकेश, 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 पृथक्केशिनिषूदन। अर्जुन उवाच, संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम्, त्यागस्य च हृषीकेश पृथक्केशिनिषूदन। Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.